ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ವೈಶಾಖ ಮಾಸ ಶ್ರೀ ವಿಷ್ಣು ದೇವರು ಹಾಗೂ ಅವರ ಅವತಾರ ದೇವರನ್ನು ಆರಾಧಿಸುವ ಮಾಸ. ಈ ಮಾಸದಲ್ಲಿ ವೆಂಕಟೇಶ್ವರ ದೇವರ ಆರಾಧನೆಗೆ ವಿಶೇಷ ಪ್ರಾಮುಖ್ಯತೆಯನ್ನು ಕೊಡಲಾಗಿದೆ. ಇವತ್ತು ಮೂರನೇ ವೈಶಾಖ ಶನಿವಾರ. ಈ ಅದ್ಭುತ ದಿನ ನಾವು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದ್ವಾದಶ ಮಂಜರಿಕಾ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಸರ್ವ ಪಾಪನಾಶವಾಗ್ತದೆ, ಮುಕ್ತಿ ದೊರೆಯುತ್ತದೆ. ದೇವರೇ ಭಕ್ತರ ಯೋಗಕ್ಷೇಮವನ್ನು ನೋಡ್ಕೊಳ್ತಾರೆ, ಶನಿದೋಷದಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ, ಹಣಕ್ಕೆ ಸಂರಕ್ಷಣೆ ಸಿಗ್ತದೆ, ಭಯವನ್ನು ಈ ಮಂತ್ರ ದೂರ ಮಾಡ್ತದೆ, ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ ಮತ್ತು ಲಕ್ಷ್ಮೀತಾಯಿಯ ಕೃಪೆಯೂ ದೊರೆಯುತ್ತದೆ. ಇವತ್ತು ಶುಭಯೋಗವೂ ಇದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಜೀವನದಲ್ಲಿರುವ ಘೋರ ಕಷ್ಟಗಳೆಲ್ಲ ತುಂಬಾ ಬೇಗ ನಾಶವಾಗಿ ಶುಭ ಫಲಗಳಾದ ಸುಖ ಸಂತೋಷ ದೊರೆಯುತ್ತವೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಭಕ್ತಿಯ ಒಂದು ಸತ್ಯಕಥೆಯನ್ನು ಕೇಳುವ. ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದೇವರ ಭಕ್ತರು ಈ ಕಥೆಯನ್ನು ಕೇಳಲೇಬೇಕು. ಆಂಧ್ರಪ್ರದೇಶದ ಗುರುವಾಯಿ ಎನ್ನುವ ಊರಿನಲ್ಲಿ ಭೀಮಯ್ಯ ಅನ್ನುವ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದೇವರ ಭಕ್ತರೊಬ್ಬರು ಇದ್ರು. ಭೀಮಯ್ಯ ಅವರು ಕುಂಬಾರರಾಗಿದ್ರು. ಅವರಿಗೆ ತಿರುಪತಿ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ದೇವರ ದರ್ಶನ ಮಾಡಬೇಕು ಅನ್ನುವ ಆಸೆ ಇತ್ತು. ಆದರೆ ಅವರ ಬಳಿ ಅಷ್ಟೊಂದು ಹಣವಿರಲಿಲ್ಲ. ಹಾಗಾಗಿ ಅವರು ತಮ್ಮ ಮನೆಯಲ್ಲೇ ದೇವರ ಭಕ್ತಿಯನ್ನು ಮಾಡ್ತಿದ್ರು ಮತ್ತು ಪ್ರಾಣಿ ಪಕ್ಷಿಗಳಿಗೆ ಆಹಾರವನ್ನು ಕೊಡ್ತಿದ್ರು. ಹೀಗೆ ನಡೀತಾ ಇದ್ದಾಗ ಒಂದು ಶನಿವಾರದ ರಾತ್ರಿ ಭೀಮಯ್ಯ ಅವರಿಗೆ ವೆಂಕಟೇಶ್ವರ ದೇವರು ಕನಸಿನಲ್ಲಿ ಬಂದು ದರ್ಶನ ಕೊಟ್ಟರು ಮತ್ತು ಅವರಿಗೆ ಮುಕ್ತಿಯನ್ನು ಕೊಡುವ ಮಾತು ಕೊಟ್ಟು ಅಲ್ಲಿಂದ ಮಾಯವಾದ್ರು. ಮರುದಿನ ಭೀಮಯ್ಯ ಅವರು ಅತ್ಯಂತ ಭಕ್ತಿ ಹಾಗೂ ಪ್ರೀತಿಯಿಂದ ಮಣ್ಣಿನಿಂದ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದೇವರ ಮೂರ್ತಿಯನ್ನು ಮಾಡಿ ಆ ಮೂರ್ತಿಗೆ ಮಣ್ಣಿನಿಂದ ಮಾಡಿದ ಹೂವನ್ನು ಅರ್ಪಿಸಲಿಕ್ಕೆ ಶುರು ಮಾಡಿದ್ರು. ಇದೇ ಸಮಯದಲ್ಲಿ ಆ ಊರಿನ ರಾಜರು ಕೂಡ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದೇವರ ದೇವಾಲಯದಲ್ಲಿ ದೇವರಿಗೆ ಬಂಗಾರದ ಹೂವನ್ನು ಅರ್ಪಿಸಲಿಕ್ಕೆ ಶುರು ಮಾಡಿದ್ರು. ಆದರೆ ಆಶ್ಚರ್ಯ ಅಂದರೆ ಆ ಬಂಗಾರದ ಹೂವುಗಳ ನಡುವೆ ಮಣ್ಣಿನ ಹೂವುಗಳು ತನ್ನಷ್ಟಕ್ಕೆ ತಾನೇ ಪ್ರತ್ಯಕ್ಷವಾಗ್ತಿತ್ತು. ಈ ವಿಷಯವನ್ನು ಗಮನಿಸಿ ದೇವಾಲಯದ ಪಂಡಿತರು ಈ ವಿಷಯವನ್ನು ರಾಜರಿಗೆ ಹೇಳಿದ್ರು. ಅದೇ ರಾತ್ರಿ ರಾಜರಿಗೆ ಕನಸಿನಲ್ಲಿ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದೇವರು ಬಂದು, ನನಗೆ ನಿನ್ನ ಬಂಗಾರದ ಹೂವುಗಳಿಗಿಂತ ಗುರುವಾಯಿಯಲ್ಲಿ ವಾಸಿಸುವ ಭೀಮಯ್ಯ ಅನ್ನುವ ಭಕ್ತನ ಮಣ್ಣಿನ ಹೂವುಗಳು ತುಂಬಾ ಇಷ್ಟ ಎಂದು ಹೇಳಿದ್ರು. ಮರುದಿನ ರಾಜರು ಭೀಮಯ್ಯನ ಮನೆಗೆ ಹೋಗಿ ಅವನಿಗೆ ನಮಸ್ಕಾರ ಮಾಡಿದ್ರು. ಈ ಕಥೆಯಿಂದ ನಾವು ಏನು ಅರ್ಥ ಮಾಡ್ಕೊಳ್ಬೇಕಂದ್ರೆ, ದೇವರು ವೈಭವವನ್ನು ನೋಡುವುದಿಲ್ಲ, ಬರೀ ಪ್ರೀತಿ ಮತ್ತು ಭಕ್ತಿಯನ್ನು ನೋಡ್ತಾರೆ ಎಂದು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಗಣೇಶ ಚತುರ್ಥಿ ಅಂದು ಯಾವ ದೇವರನ್ನು ನೋಡಬಾರದು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಚಂದ್ರದೇವರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ತಂಗರಾಜ್ ರಾಯರ್. ತಂಗರಾಜ್ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಪದ್ಮಾವತಿಯಲ್ಲಿ ಪದ್ಮ ಎಂದರೇನು? ಎ ಮಲ್ಲಿಗೆ, ಬಿ ಕಮಲ, ಸಿ ದಾಸವಾಳ, ಡಿ ಸೇವಂತಿಗೆ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ದ್ವಾದಶ ಮಂಜರಿಕಾ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ತನ್ನಾಮಕೋ ವೆಂಕಟಾದ್ರಿಃ ಸ್ಮರತೋ ವೆಂಕಟೇಶ್ವರಃ ಸದ್ಯಃ ಸಂಸ್ಮರಣಾದೇವ ಮೋಕ್ಷ ಸಾಮ್ರಾಜ್ಯಮಾಪ್ನುಯಾತ್ ಭೂಯಾಃ ಶರಣ್ಯೋ ಮೇ ಸಾಕ್ಷಾತ್ ದೇವೇಶೋ ಭಕ್ತವತ್ಸಲಃ ಶ್ರಿತಚಾತಕ ಸಂರಕ್ಷಂ ಸಿಂಹಾದ್ರೀಶಂ ಭಜಾಮಹೇ. ತನ್ನಾಮಕೋ ವೆಂಕಟಾದ್ರಿಃ ಸ್ಮರತೋ ವೆಂಕಟೇಶ್ವರಃ ಸದ್ಯಃ ಸಂಸ್ಮರಣಾದೇವ ಮೋಕ್ಷ ಸಾಮ್ರಾಜ್ಯಮಾಪ್ನುಯಾತ್ ಭೂಯಾಃ ಶರಣ್ಯೋ ಮೇ ಸಾಕ್ಷಾತ್ ದೇವೇಶೋ ಭಕ್ತವತ್ಸಲಃ. श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षात् देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे। तन्नामको वेङ्कटाद्रिः स्मरतो वेङ्कटेश्वरः। सद्यः संस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। भूयाः शरण्यो मे साक्षाद्देवेशो भक्तवत्सलः। श्रितचातकसंरक्षं सिंहाद्रीशं भजामहे।